శ్రీ గణపతి గాయత్రి మంత్రం తలచిన కార్యమునందు విజయము చేకూరుటకు ఈ మంత్రం 108 సార్లు జపించవలెను ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నోదంతి ప్రచోదయాత్. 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 ఓం తత్పురుషాయ విద్మహే వక్రతుండాయ ధీమహి తన్నోదంతి
प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः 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 प्रचोदयात्।
पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्। ॐ तत्पुरुषाय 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 विद्महे
वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि
तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि
प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः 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 प्रचोदयात्।
तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्तिः प्रचोदयात्। ॐ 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 तत्पुरुषाय विद्महे
वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि
तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति हि प्रचोदयात्। ఈ వీడియో కనుక మీకు నచ్చితే వెంటనే లైక్ కొట్టి షేర్ చేయండి. మరిన్ని వీడియోస్ చూడాలనుకుంటే వెంటనే సబ్స్క్రైబ్ చేయండి. థాంక్యూ.